अस्तु तर्हि विद्या भगिनी प्रथमं श्लोकं वदति वा? पठामि संस्कृतम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्। तत्र देवशीष द्वितीयं श्लोकम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। चन्दा भगिनी तृतीयं श्लोकम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। चक्रमहोदय चतुर्थं श्लोकम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्यणनुकुर्याम विश्वं शान्तिसमन्वितम्। अस्तु, नमस्ते सर्वे कुशलिनः? आं महोदय। अस्तु, तत्र पवन महोदयः तेन भारतं गन्तव्यम् अभवत्। तत्र किञ्चित् एमर्जेन्सी रूपेण तस्य पितुः स्ट्रोक् अभवत्, अनन्तरं पिता दिवङ्गतः अपि दिनद्वयात् पूर्वं। सो तदर्थमेव तस्य अनुपस्थितौ अहम् अद्य पाठयामि। अद्य प्रायः वर्गद्वयमिति। ओम शान्तिः। अस्तु, तर्हि प्रथमं तु भवतां कोऽपि प्रश्नः? अहम् अवगतवान् यत् आरम्भे कांश्चन अंशान् वयं पठामः इति। तत्र एषः कदारभ्य पवन महोदय तान् अंशान् पाठयन् अस्ति? पुनः September 18th. September 20th. 13th. सेप्टेम्बर् 13 आरभ्य तत्र प्रथमं तु वयं सामान्यतया किं कुर्मः, तत्र भिन्नाः स्तराः भवन्ति किल। प्राथमिकस्तरः, तत्र अभ्यासपुस्तकस्तरः, अनन्तरम् अभ्यासदर्शिनीस्तरः, भाषाप्रवेश अथवा गीताप्रवेशस्य वा प्रथमभागस्तरः, अनन्तरम् इदानीं चतुर्थस्तरः। अस्माकं सामान्य व्यवस्था एवं वर्तते। प्रथमं तु सम्भाषणवर्गः अथवा सम्भाषणशिबिरम् इति वदामः, इत्युक्ते प्राथमिकस्तरे। सो शिबिरम् इति तत्र भवति। प्राथमिकस्तरीयशिबिरं सामान्यतया भारते तु 10 दिनानि प्रतिदिनं घण्टाद्वयं प्रायः भवन्तः तस्मिन् विषये श्रुतवन्तः स्युः। अत्र तु तथा प्रायः पूर्वं कृतं, परन्तु अद्यत्वे तथा न कुर्मः। परन्तु 10 दिनानि कदाचित् अत्र कैलिफोर्निया मध्ये अटलांटा इत्यादिषु स्थानेषु कार्यकर्तारः तथा 10 दिनात्मक सम्भाषणशिबिरं पाठयन्ति। परन्तु अन्यत्र सामान्यतया तत्र वीकेंड वर्कशॉप रूपेण वा अथवा 5 दिनानि, उदाहरणं सोमवासरतः शुक्रवासरपर्यन्तं किमपि तादृश भिन्न फ्लेवर इति वदामः। तदनुगुणं प्राथमिकसम्भाषणशिबिरे यान् अंशान् वयं सामान्यतया पाठयामः तान् एव अंशान् पाठयामः, परन्तु सम्पूर्णतया पाठितुं न शक्नुमः। किमर्थमित्युक्ते 10 दिनात्मकं प्रतिदिनं घण्टाद्वयम् इत्युक्ते आहत्य 20 घण्टाः तत्र भवन्ति। वीकेंड वर्कशॉप अथवा वन डे वर्कशॉप किमपि भवति चेत् तत्र तु प्रायः 6 घण्टाः, कदाचित् 8 घण्टाः अथवा कदाचित् 10 घण्टाः एव तत्र भवन्ति। इत्युक्ते यत्तत् वयं सम्भाषणशिबिरे पाठयामः 20 घण्टात्मक
शिबिरे तावत् घण्टात्मके शिबिरे तावत् अत्र पाठयितुं न शक्नुमः, परन्तु किञ्चित् आरम्भिक अंशान् पाठयित्वा अनुवर्तनवर्गरूपेण पाठयामः। सम्भाषणशिबिर यदा पाठयामः 10-दिनात्मकशिबिरं तत्रापि अनुवर्तनवर्गः इति भवति। तदेव वयं साप्ताहिकवर्गः भाषावर्गः इति इदानीं भवन्तः अत्र आगत्य पठन्ति किल भाषावर्गः इति। 2019 तत्पूर्वं तथैव भवति स्म, अभिमुखशिबिरं तदनन्तरम् अनुवर्तनवर्गः। सो उदाहरणं अभ्यासपुस्तकस्तरे सम्भाषणशिबिरं प्रथमं तदनन्तरम् अनुवर्तनवर्गः, तत् समाप्य अभ्यासदर्शिनीस्तरे पुनः द्वितीयस्तरीयशिबिरम् आरम्भे अनन्तरं द्वितीयस्तरीय अनुवर्तनवर्गः, तथैव तत् समाप्य तृतीयस्तरे पुनः सम्भाषणशिबिरम् इत्युक्ते तत्तत् स्तरीय अंशान् भवन्तः अवगच्छन्तु, छात्राः अवगच्छन्तु इति कृत्वा तत्रत्य अंशान् एव वयं पाठयामः। सो तृतीयस्तरीयशिबिरम् अनन्तरम् अनुवर्तनवर्गः, तथैव तत् समाप्य चतुर्थस्तरं यथा इदानीं भवन्तः अत्र आगत्य पठन्तः सन्ति, तत्रापि चतुर्थस्तरीयशिबिरम् आरम्भे तत्र कांश्चन मुख्य अंशान् वयं पठामः, तदनन्तरम् अनुवर्तनवर्गः। तत्र भाषाप्रवेशस्य द्वितीयभागं वा गीतासोपानस्य द्वितीयभागं वा स्वीकृत्य सर्वं पुस्तकं तत्र ये अंशाः सन्ति सर्वं पठामः। अनुवर्तनवर्गः इति अवगच्छन्ति किल यत् वदामि? आदौ शिबिरम् अनन्तरम् अनुवर्तनवर्गः। कोविड् आगतं, तत्र किमपि अभवत्, तेन किञ्चित् आन्लैन् रूपेण वयं कर्तुम् आरब्धवन्तः, परन्तु सः क्रमः नास्ति, एतत् क्रमः नास्ति। कोविड् मध्ये यत् कृतं तद् आपत्कालीन व्यवस्था एव, दट् इस् नाट् दि वे टु डु। तद् वयं कर्तुमपि न इच्छामः, परन्तु अन्या गतिः नास्ति, तथा कृतवन्तः। इत्युक्ते शिबिरं न भवति, वर्गः भवति, तथा तदर्थमेव इदानीं तु चतुर्थस्तरे केषुचन केन्द्रेषु अभिमुखवर्गः भवितुं न अर्हति इति कृत्वा एवम् आन्लैन् माध्यमेन कर्तुम् अङ्गीकृतवन्तः सन्ति प्रौढशिक्षणगणस्य कार्यकर्तारः। तदनुगुणं पवन् महोदय अपि अधुना पाठयति। सो आदौ तत्र चतुर्थस्तरीयशिबिरं यद् भवति, शिबिरे यान् अंशान् वयं पठामः इति अस्ति, तान् अंशान् प्रथमं पठित्वा अनन्तरमेव अनुवर्तनवर्गः इति भवति। इत्युक्ते पुस्तकं स्वीकृत्य पठामः। सो इदानीं भवन्तः वदन्ति सेप्टेम्बर् 20 वा किमपि कश्चित् दिनाङ्कः सूचितः भवद्भिः, तदारभ्य एषः वर्गः प्रवर्तते इति। सो तदारभ्य सः शिबिरस्य अंशान् एव पाठयन् अस्ति किल? आं महोदय। अस्तु। चन्द्रशेखर महोदयः मां सूचितवान् यत् एतावत्पर्यन्तं सः तत्र प्रथम सामान्यतया एतत् शिबिरं वर्क्शाप् 5 दिनात्मकं भवति, प्रतिदिनं घण्टाद्वयं भवति, 10 घण्टात्मकं शिबिरम्। अभिमुखं भवति चेत् वयं सर्वे एकत्र भवामः, तत्र शिक्षकः अपि इत्युक्ते जनाः तत्र भवन्ति, किमपि सूचयति चेत् सर्वे अवगच्छन्ति इति सुलभं भवति। परन्तु आन्लैन् माध्यमं किल, कदाचित् न शृणुमः सम्यक् रीत्या, वैफै कार्यं न करोति, अनन्तरं कः किं कदा वदतु इति भ्रमः भवति इत्यादिकं, तेन मन्दं चलति। भवतु नाम इदानीम् एतावत्पर्यन्तं तत्र एषः सूचितवान्, कः? चन्द्रशेखरः, यत् भवन्तः एतावत्पर्यन्तं दिनद्वयस्य तत्र शिबिर पाठ्यक्रमस्य इत्युक्ते तद् तावत् पठितवन्तः इति। सो तर्हि एकक्षणम् अस्तु, अत्र
गन्तव्यं पुनः आगत्य शेर् करणीयम्। अस्तु, अहं किञ्चित् दर्शयामि, भवन्तः पठित्वा एतं विषयं जानामि, विषयं न जानन्ति चेत् लिखन्तु, अनन्तरं पृच्छामि, अस्तु वा? सो द्रष्टुं शक्नुवन्ति? अस्तु, तत्र चतुर्थस्तरस्य पाठ्यक्रमः भाषाप्रवेशः द्वितीयभागः अथवा गीतासोपानस्य द्वितीयभागः। प्रथमघण्टाद्वयं, प्रथमदिने यदा मिलामः तदा। तृतीयस्तरस्य पुनस्मारणम् इत्युक्ते भाषाप्रवेश प्रथमभागे यत् वयं पठितवन्तः, तत्र यत् वयम् अभ्यासं कृतवन्तः, यस्य अभ्यासं कृतवन्तः तस्य पुनस्मारणम् इति, पुनः वयं स्मरामः इति। सो तत्र विभक्तिरूपाणाम् अभ्यासः, तत्र सर्वाणि अजन्तपदानि, अजन्त इत्युक्ते अजन्तपदं नाम तत्र स्वरान्तमिति, स्वरः इत्युक्ते अच् इत्युक्ते स्वरः इति अर्थः व्याकरणे। तत्र अकारान्तः पुल्लिङ्गः रामशब्दः उदाहरणं, तस्य रूपाणि, तथैव इकारान्त पुल्लिङ्गशब्दः हरिशब्दः, उकारान्त पुल्लिङ्गः गुरुशब्दः, तथा सर्वाणि अजन्तपदानि। अस्तु वा? अनन्तरं क्रियापदानाम् अभ्यासः। क्रियापदानाम् अभ्यासः तत्तु तु चत्वारः लकाराः, लट् लृट् लोट् लङ्। लट् इत्युक्ते वर्तमानकालः, लृट् इत्युक्ते भविष्यत्कालः, लोट् इत्युक्ते आज्ञाप्रार्थनादिषु गच्छतु इति प्रयोगः यः अस्ति सः प्रयोगः, तादृशरूपाणि। लङ् इत्युक्ते भूतकालस्य। एवं चतुर्णां लकाराणां त्रिषु वचनेषु त्रिषु पुरुषेषु च रूपाणि तत्र। अनन्तरं हलन्तपदानाम् उपस्थापनम् इत्युक्ते तत्र भवत् इति शब्दः, तस्य पदस्य प्रथमं तु पुनस्मारणं भवति, तदनन्तरं तृतीयस्तरे सामान्यतया अजन्तशब्दानां पाठनं भवति। इदानीं हलन्तपदानाम् उपस्थापनम् इत्युक्ते, हलन्त इत्युक्ते व्यञ्जनान्तम् इति अर्थः। यत् उदाहरणं भवान् इति प्रयोगः इत्युक्ते पदमस्ति, भवत् शब्दः, तत्र तकारान्तः पुल्लिङ्गः भवत् शब्दः उदाहरणं, तस्य रूपाणि। तत्र सप्तसु विभक्तिषु तस्य उपस्थापनं पुनः पाठनं तत्र। तथैव अन्यानि हलन्तपदानि भवन्ति अथवा हलन्तशब्दाः भवन्ति, तेषां रूपाणि सुहृद् इति, सरित् इति, चक्षुष् इति इत्यादीनाम् उपस्थापनम्। एतत् सर्वं प्रथमघण्टाद्वये वयं तत्र किञ्चित् उपस्थापनरूपेण पठामः इति अस्ति। अस्तु वा? अनन्तरं भवन्तः यत्तत् जानन्ति न जानन्ति लिखन्तः सन्ति इति चिन्तयामि। अनन्तरं पृच्छामि, भवद्भिः वक्तव्यम्, एतद् जानामि, एतद् न जानामि, एतद् इत्युक्ते किम्, अथवा प्रश्नः अस्ति, सन्देहः अस्ति इत्यादिकं। द्वितीयदिने अथवा द्वितीयघण्टाद्वये धातुपरिचयः इति, तत्र पदव्यवस्था इति भवति। पदव्यवस्थायाम् आरम्भे क्रियापदानां विषये, तत्र विशेषतया धातुविषये। सो धातूनां भिन्नरीत्या तत्र विभजनं भवति। एकरीत्या विभजनं नाम परस्मैपदी धातवः, आत्मनेपदी धातवः, उभयपदी धातवः इति त्रिधा धातवः विभक्ताः। परस्मैपदी धातवः इत्युक्ते यथा गम् इति धातुः, गच्छति इति लट्लकारे तस्य प्रथमपुरुषे रूपं भवति, गच्छति। सो गच्छति, गच्छतः, गच्छन्ति, अथवा उत्तमपुरुषे गच्छामि, गच्छावः, गच्छामः इति तादृशरूपाणि यत्र भवन्ति
तेषां क्रियापदानां धातवः ये सन्ति ते धातवः परस्मैपदी धातवः इति वयं वदामः। तथैव उदाहरणं तत्र वर्तते अथवा वर्धते इति क्रियापदम्। तत्र रूपाणि किञ्चित् भिन्नप्रकारेण भवन्ति। वर्तते, वर्तते, वर्तेते, वर्तन्ते इति तथा। यदा रूपाणि तथा भवन्ति तदा वयं तेषां क्रियापदानां धातवः ये भवन्ति तान् वयम् आत्मनेपदिनः इति वदामः। आत्मनेपदी धातवः इति। केचन धातवः द्विधा अपि भवन्ति, इत्युक्ते तेषां परस्मैपदी रूपाणि अपि भवन्ति, आत्मनेपदी तत्र उभयपदिनः। तद् तत्र पदव्यवस्था का। अनन्तरं तथैव धातूनां द्वितीयविभजनं भवति। सकर्मकः धातुः अथवा अकर्मकः धातुः इति। एतत् वयम् आरम्भिकस्तरे किञ्चित् पठितवन्तः। उदाहरणं बालकः पठति। बालकः किं पठति? बालकः पुस्तकं पठति। उदाहरणं। तर्हि बालिका हसति। बालिका किं हसति तत्र उत्तरं न भवति। तर्हि हसति इति क्रियापदं, हस् इति धातुः, सः धातुः अकर्मकः। इत्युक्ते तत्र कर्तरीप्रयोगे कर्मपदं भवितुं न अर्हति इति। परन्तु पठति इति क्रियापदं, पठ इति धातुः, बालकः पुस्तकं पठति, तत्र कर्मपदमस्ति। कर्तरीप्रयोगे कर्मपदं भवति चेत् तर्हि सकर्मकः धातुः इति वदामः। सकर्मकः अकर्मकः इति। अस्तु वा? अनन्तरं तथैव तत्र धातूनाम् अन्य विभजनमपि भवति। गणः इति वदामः। गणाः इति। दशसु गणेषु धातवः विभक्ताः सन्ति। उदाहरणं भू इति धातुः, भवति इति क्रियापदं। तत्र भू इति धातुः न केवलं भू इति धातुः, तथैव अनेके धातवः, प्रायः क्लोस् टु 1500 वा किमपि, 1200 to 1500, अहमपि संख्यां न स्मरामि। ते सर्वे धातवः भुवादिगणे प्रथमगणे एव सन्ति। भू आदिगणः, भुवादिगणः, भुवादयः इति वदामः। तस्मिन् गणे ते सन्ति। तथैव उदाहरणं चुर् इति धातुः चोरयति इति क्रियापदं, सः दशमगणः। सो तथा प्रथमगणः, द्वितीयगणः, तृतीयगणः, तथा प्रतिगणं आरम्भे यः धातुः भवति तदनुगुणं भुवादयः, चुरादयः तथा वदामः। तथा दशसु गणेषु धातवः विभक्ताः। एवं त्रिधा अत्र इतोपि अन्यानि विभजनानि सन्ति, परन्तु परस्मैपदी अथवा आत्मनेपदी तत्र रूपं कथं भवति इति। अनन्तरं सकर्मकः वा अकर्मकः वा इति। कर्मपदं कर्तरी प्रयोगे वाक्ये तत्र कर्मपदं भवितुम् अर्हति अथवा न अर्हति, तदनुगुणं सकर्मकः अकर्मकः इति। अनन्तरं दशसु गणेषु तत्र प्रथमगणः, द्वितीयगणः तथापि एवं त्रिधा धातूनां विभजनं भवितुम् अर्हति। तथैव लकाराः इति वयं, लकाराः इत्युक्ते रूपाणि। वयं तु जानीमः 10 लकाराः सन्ति। 10सु लकारेषु 6 लकाराः कालसूचकलकाराः, 4 लकाराः भावसूचकाः। कालसूचकाः भावसूचकाः इति वदामः। लट् लकारः वर्तमानकालः, सो कालं सूचयति, तदर्थमेव लट् लकारः इत्युक्ते कालसूचकः। गच्छतु इति लोट् लकारः, परन्तु तत्र कालः नास्ति, भावः अस्ति, तदर्थमेव लोट् लकारः भावसूचकलकारः। तथा 6 कालसूचकलकाराः, 4 भावसूचकाः। तदनन्तरं वयं अनन्तरं पठामः पुनः।
अनन्तरं तत्र विशेषतया विधिलिङ्ग् लकारविषये वयं तु आत्मने तत्र लट् लकारस्य रूपाणि ज्ञातवन्तः। गच्छति इति परस्मैपदीरूपं, वर्तते इति आत्मनेपदीरूपं, अन्यरूपाणि। तथैव विधिलिङ्ग् तत्र कथं भवति? पुनः गम् इति धातुः, गच्छति इति लट् लकारे, गच्छेत् इति विधिलिङ्ग् लकारे। तत्र आत्मनेपदी भवति चेत् तत्र वर्तते इति अस्ति लट् लकारे, वर्तेत इति तत्र विधिलिङ्ग् लकारः। सो एवं तत्रापि रूपाणि पठामः इति अस्ति। इत्युक्ते पौन् महोदयः प्रायः पाठितवान् स्यात्। तथैव अग्रे गत्वा आत्मनेपदीनां धातूनां चतुर्षु लकारेषु तत्र लट्, लुट्, लोट्, लङ्। लट् इत्युक्ते वर्तमानकालः, लुट् भविष्यत्कालः, लोट् आज्ञाप्रार्थनादिषु, लङ् इत्युक्ते भूतकालः। एवं चतुर्षु लकारेषु आत्मनेपदीरूपाणां धातूनां रूपाणि कथं भवन्ति इति तत्र। सो एतावत् महोदयः पाठितवान् इति चन्द्रशेखरः सूचितवान्। इदानीं भवन्तः प्रायः लिखितवन्तः स्युः। अहं पुनः स्टाप् शेरिङ्ग् करोमि। कथं करणीयम्, अत्र कुत्र अस्ति तद्? एकक्षणं, मम अत्र प्राप्तम्। अस्तु, लिखितवन्तः वा किञ्चित्? इदानीं भवन्तः सर्वे दिनद्वयस्य अपि अवगच्छन्ति वा? प्रथमदिनस्य द्वितीयदिनस्य कुत्रापि प्रश्नः अस्ति कस्यापि? प्रायः आत्मनेपदी धातूनां लकारः सूक्ष्मरूपेण पठितवन्तः। पठितवन्तः न पठितवन्तः प्रायः। हाँ, तद् सूक्ष्मरूपेण तु पठनीयं। तद् तन्निमित्तं तत्र केवलम् अत्र उपस्थापनं भवति। अनन्तरं तु उदाहरणं भवान् मां पृच्छति, हे गोविन्द, तत्र वृत् इति धातुः वर्तते इति लट् लकारे, तस्य भवान् चतुर्षु लकारेषु लिखतु, वदतु। अहं न जानामि, तदर्थमेव कोशः अस्ति। तत्र अस्माभिः किं करणीयमस्ति? रूपम् एवं भवति तद् ज्ञातव्यं। सर्वं कण्ठस्थीकरणीयमिति नास्ति। इत्युक्ते यदा वयं सम्भाषणं कुर्वन्तः भवामः, लिखन्तः भवामः, पठन्तः भवामः, तद् सामान्यतया आगच्छति स्वयं। तत् ओ अस्तु, उदाहरणं दर्शयामि अत्र। एकक्षणम्, अत्र कथं करणीयम्? अस्तु, प्राप्तवान्। तद् कथं करणीयम्? एवम् इदानीम् एवम् अस्ति। एतत् भवान् तु आत्मनेपदी पृष्टवान्। अहमत्र तु परस्मैपदी धातुः, पट् इति धातुः द्रष्टुं शक्नुवन्ति? तदहं दर्शयामि। पट् इति धातुः, पठ इति धातुः व्यक्तायां वाचि इति। तत्र इत्युक्ते यदा वयं किमपि तत्र किं वदामः, वक्तुमिच्छामः, तस्मिन् अर्थे। इत्युक्ते वक्तुमिच्छामः तत्र तथा कर्तुमिच्छामः, तदा पठति इति भवति। अस्तु वा? परस्मैपदी तत्र। तत्र पठति, उदाहरणं लट् लकारः अस्ति, रूपाणि वयं प्रायः जानीमः, पठति, पठतः, पठन्ति इति। परन्तु कोऽपि मां पृच्छति, लिट् लकारे किं रूपम् इति। अहं न जानामि। मया किं करणीयं भवति,
एतादृश करपत्रं स्वीकृत्य ओ पपाठ इति प्रथमपुरुषे अस्ति इति। अथवा लुट्लकारः पठिता पठितारौ न जानामि, अथवा सामान्यं सामान्यं नाम पठति पठतः पठन्ति पठामि पठावः पठामः, षड्रूपाणि। तत्र विशेषतया 4 रूपाणि पठति पठन्ति पठामि पठामः, पठिष्यति पठिष्यन्ति पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः इति अन्ये 4 रूपाणि। अनन्तरं लोट् लकारे तत्र पठतु पठन्तु पठानि पठाम इति। तथैव लङ् लकारे अपठत् अपठन् अपठम् अपठाव अपठाम। अनन्तरं विधिलिङ्ग् तत्र अस्ति पठेत् पठेयुः पठेयं पठेम। एतत् किमर्थं सूचयामि इत्युक्ते कोऽपि मां पृच्छति, हे गोविन्द भवान् सर्वाणि रूपाणि जानाति वा? पठ् धातोः जानामि, परन्तु झटिति वक्तुं न शक्नोमि अथवा लेखितुं न शक्नोमि। परन्तु यदा अहं सम्भाषणं करोमि रूपम् आगच्छति मम मनसि, यद्यपि अहं न स्मरेयम्। इत्युक्ते एवमस्ति, उदाहरणं कथं वक्तव्यम्, उदाहरणम् अहं तु कर्णाटकतः, कोऽपि मां पृच्छति, हे कर्णाटके कति जिल्लाः सन्ति? अहं न स्मरामि इदानीं, प्रायः 29 वा अथवा कतिचन सन्ति। तत् जिल्लानां नामानि वदति वा? न जानामि अहं। परन्तु कोऽपि किमपि वदति, हे भवान् तत्र गतवान् वा इति, तत् स्मरणे आगच्छति, हे न गतवान्, तां जिल्लां स्मरामि। तत् इत्युक्ते यद्यपि कोऽपि मां पृच्छति, भवान् एतानि नामानि जानाति वा? A to Z वक्तुं शक्नोति वा? न, मम तत्र स्मरणशक्तिः तावती नास्ति। परन्तु कोऽपि मां वदति, हे दावणगेरे इति जिल्ला, तस्मिन् विषये किञ्चित् वक्तुं शक्नोति? वक्तुं शक्नोमि अहम्। इत्युक्ते यावत् जानामि तावत्, मम भगिनी तत्र वसति इत्यादिकं। तथा अवगच्छन्ति वा यत् वदामि? तदर्थमेव तत्र द्विधा भवति। वयं ग्रन्थालयं गच्छामः किल, ग्रन्थालये द्विधा पुस्तकानि भवन्ति। एकविधं भवति, तत् पुस्तकं भवन्तः बाटकार्थं स्वीकर्तुं शक्नुवन्ति, बहिः नेतुं शक्नुवन्ति। अपरं पुस्तकं भवति रेफरेन्स् पुस्तकम् इति, तद् कदापि न दीयते। तत्रैव गत्वा तद् उद्घाट्य तत्रैव पठित्वा पुनः तत्रैव स्थापनीयं भवति। सो धातुरूपाणि तथा एकरीत्या मीन् तद् न ज्ञातव्यं वा? न, तथा न वदामि। पठनीयम् अस्माभिः, रूपाणि एकरीत्या करणीयं, परन्तु कण्ठस्थीकरणं न अपेक्षितं। तत्र मीन् कण्ठस्थीकर्तुं कोऽपि इच्छति, करोतु, नाम चिन्ता नास्ति। तस्य शक्तिः, स्मरणशक्तिः अधिका वर्तते, तस्य आसक्तिः तत्र अस्ति, तत् करोतु, उत्तमं। परन्तु मुख्यतया अस्माभिः प्रयोगविषये चिन्तनीयम्। इत्युक्ते उदाहरणम्, इदानीं रूपाणि सन्ति, तेषां वाक्यप्रयोगः कथं, तद् ज्ञातव्यं। तद् जानीमः चेत् तद् रूपं यदा कदापि भवतु, लिखामः पठामः, आगच्छति। पुनः पुनः वदामि, सम्भाषणं तद् रूपम् इतः न निस्सरति, तर्हि भवान् अथवा भवती यत्किमपि कण्ठस्थीकरोतु, तस्य लाभः कोऽपि नास्ति। अस्तु, इदानीं तु अन्यत् किमपि अस्ति? ओ गोविन्दः उक्तवान्, तर्हि मया तद् न पठनं, तथा नास्ति। करपत्राणि प्राप्तवन्तः वा भवन्तः? करपत्राणि पठन्तु। कदाचित् तत्र मुद्रणदोषः भवेयुः, मुद्रणदोषाः सन्ति चेत् सूचयन्तु, वयं तत्र एतत् कुर्मः। अनन्तरं वाक्यानि रचयितुं प्रयत्नं कुर्वन्तु। उदाहरणं, इदानीमेव अभ्यासं कुर्मः। सो पठति, पठ् धातुः, अस्तु वा? वयं किं कुर्मः?
लट् लकारे एकैकं वाक्यं वदति शीघ्रम्। अस्तु वा, समयः नास्ति, बहु पठनीयम् अस्ति, तदर्थमेव। अस्तु वा, चक्रमहोदय, लट् लकारे प्रथमपुरुषे एकवचने एकं वाक्यं पठति, पठ धातुः। बालः पुस्तकं पठति। दिनेश महोदय, तदेव द्विवचने। बालकौ पुस्तकं पठन्तौ। भवान् प्रायः अद्य तु अक्टोबर् 11 अस्ति, भवान् प्रायः नवम्बर् मासं गतवान्, नवम्बर् वा अथवा एण्ड् आफ् अक्टोबर् गतवान्। पठन्तौ इति तत्र शत्रुप्रत्ययः इति भवति। पठन् पठन्तौ इति पठ, तद् कृदन्तरूपं, तद् भिन्नं, पठन्तौ न। पुनः पठतः, पठति पठतः, बालकौ पुस्तकं पठतः। पठन्तौ कुर्वन्तौ तद् भिन्नं रूपं, तत्र तु प्रथमं तु क्रियापदं नास्ति, तद् इत्युक्ते नामपदं, तन्नाम रुदन्तरूपं तत्र। सो पठन्तौ इति भिन्नं। सो बालकौ पुस्तकं पठतः। सो तत्र प्रायः दिनेश महोदयस्य तत्र किं जातम्, आरम्भे सः तु चक्रमहोदय उक्तवान् बालकः पुस्तकं पठति इति। अहम् उक्तवान् तदेव द्विवचने वदतु इति उक्तवान् दिनेश महोदय। दिनेश महोदय चिन्तयन् अस्ति, मीन् प्रायः न जानामि, केवलं तस्य मनसि किम् आगतं न जानामि, परन्तु मम ऊहा एवम् अस्ति। अस्तु, द्विवचने वक्तव्यम्, इदानीं पुस्तकम् इति अस्ति, तत्रापि द्विवचनं भवतु वा किम् इति प्रायः सः अपि चिन्तयन् तत्र सः तत्र सुलभ उपायः कः इत्युक्ते, इदानीं इदानीं किम् अस्ति, अभ्यासः कस्य अभ्यासः, क्रियापदस्य अभ्यासः। पठति इति अस्ति, पठति इति एकवचने अस्ति, तस्य प्रथमं तस्य द्विवचनरूपं चिन्तयामः, अन्यत् किमपि न चिन्तयामः। यदा परिवर्तनं करणीयमस्ति, अहं पूर्वम् एकवारम् उक्तवान् आसम्, प्रायः भवन्तः श्रुतवन्तः स्युः, चाय् अंड मसाला चाय्। अत्र चाय् एव एसेन्शियल् किम् अस्ति तदेव चिन्तयन्तु। पठति इति अस्ति, तस्य द्विवचनरूपं, तद् पर्याप्तं। सो पठति पठतः, सो पठति बालकः पठति, पठतः बालको पठतः। अन्यत् सर्वं यत्किमपि भवतु, यथा पूर्वमासीत् तथैव तिष्ठति। पुस्तकं पुस्तकं पठति, गृहे बालकौ पुस्तकं गृहे पठतः। सप्तवादने बालकौ गृहे सप्तवादने पुस्तकं पठतः। अवगच्छन्ति वा? सो परिवर्तनविषये, व्याकरणसमये मीन् परिवर्तनविषये एतादृशसन्दर्भेषु एसेन्शियल् किं तद् चिन्तनीयं। चाय् मसाला अनन्तरं योजयामः, तस्य परिवर्तनं न भवति। अस्तु वा? केवलं विशेषणं भवति। उदाहरणं चक्रमहोदय एवम् अवदिष्यत्, तत्र किम्, उत्तमः बालकः पठति, तत्र तु पठति पठतः बालकः बालकौ, परन्तु विशेषणमस्ति उत्तमौ बालकौ, तत्र परिवर्तनं करणीयं भवति, अन्यथा परिवर्तनं नास्ति। अवगच्छन्ति वा यत् वदामि? सर्वदा तदेव चिन्तयन्तु, कुत्र परिवर्तनम् अपेक्षितं तत् पदं गृह्णन्तु, प्रथमं तत्र परिवर्तनं कुर्वन्तु, तदनुगुणं यत्र परिवर्तनम् आवश्यकं तत्र। सो सर्वदा लेफ्ट् टु रैट् एव न गच्छन्तु, रैट् टु लेफ्ट् अपि चिन्तयन्तु। अस्तु वा? ज्योति भगिनी, बहुवचने। बालकाः पुस्तकं पठन्ति। सम्यक्, उत्तमं। देवशीष महोदय, भवान् दिनेश महोदयं तत्र अभिमुखीकृत्य
सम्बोध्य वदतु। द्वितीय क्षम्यतां मध्यमपुरुषे एकवचने। त्वं पुस्तकं पठसि। उत्तमं। हितेश महोदय, भवान् दिनेश महोदयं देवशीष महोदयं च सम्बोध्य वदतु द्विवचने। यूयं पुस्तकं पठतः। हाँ, युवां पुस्तकं पठतः। शशि भगिनी, अत्र सर्वान् सम्बोध्य वदतु बहुवचने। यूयं पुस्तकानि पठथ। पुस्तकानि किमर्थं? पुस्तकं पठथ। पुनः उक्तवान् भवती, पुनः मसाला। भवती यूयं मसाला इच्छति। पुस्तकं पठथ। पठथ सर्वदा यद् आवश्यकं तस्यैव परिवर्तनं, यस्य न आवश्यकं तद् मसाला भवति, तत्र मा गच्छन्तु एव। अस्तु वा? हाँ, विद्या भगिनी, तदेव वाक्यं उत्तमपुरुषे एकवचनं। म्यूट् मध्ये अस्ति विद्या भगिनी। अहं पुस्तकं पठामि। अस्तु, सारणीकर महोदय, भवान् भवतः सह शिवमहोदय अपि अस्ति इति चिन्तयतु। इदानीं द्विवचने वदतु उत्तमपुरुषे। आवां पुस्तकं पठावः। उत्तमं। शिवमहोदय, सारणीकर महोदयेन सह विद्या भगिनी अपि भवतः सह अस्ति इति चिन्तयतु। इदानीम् उत्तमपुरुषे बहुवचने वाक्यम्। न शिवमहोदय, भवान् पुस्तकं। भवान् न, उत्तमपुरुषे बहुवचने। उत्तमपुरुषे भवन्तः। वयं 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 पुस्तकं पठन्ति। पठामः। चिन्ता मास्तु। वयं सर्वे 50+ जनाः अत्र, कदाचित् झटिति न आगच्छति, चिन्ता न करणीया। अस्तु, सो एवं तत्र केवलम् अभ्यासार्थम् एवम् अभ्यासः करणीयः इति वदामि। तत्र पठति, पठतः, पठन्ति तथा रटनमपि कुर्वन्तु, परन्तु मुख्यतया एवं वाक्यानि कुर्वन्तु। अस्तु वा? बालकः पुस्तकं पठति, बालकौ पुस्तकं पठतः, बालकाः पुस्तकं पठन्ति, त्वं पुस्तकं पठसि, युवां पुस्तकं पठतः, तथा। अवगतम्? तत्र तथा कुर्वन्ति चेत् झटिति आगच्छति। अस्तु वा? अनन्तरं तत्र किं कदा वक्तव्यम् इति भवति। अस्तु वा? अवगच्छन्ति किल यत् वदामि? सो रटनं भवतु, रटनेन सह एवं वाक्यप्रयोगः अपि भवतु। वाक्यप्रयोगं विना रटनं तस्य एफेक्टिव्नेस् तावत् नास्ति। अस्तु वा? अस्तु, अन्य कोऽपि प्रश्नः कस्यापि? सो नीरज महोदय, भवतः प्रश्नस्य उत्तरं तत्र यावशक्य तावत् रटनं करोतु। कर्तुं न शक्नोति इत्युक्ते सूक्ष्मतया अत्र पाठनं न भवति। तत्र इत्युक्ते तद् अन्य भवान् वदति उदाहरणं रूपं कथं सिद्ध्यति इत्यादिकं, तद् व्याकरण क्लास्, तद् भिन्नं। तत्र तन्निमित्तं भवद्भिः इदानीं प्रायः 2026 वा कदापि प्रायः, सो तावत्पर्यन्तं सम्यक् रीत्या रूपाणां प्रयोगः इत्यादिकं चिन्तयन्तु। अस्तु वा? सो भवतां समीपे करपत्राणि तु सन्ति, तथैव भवन्तः प्रायः पवन् महोदय उक्तवान् स्यात्, अथवा मोहन् महोदय वा अथवा चन्द्रशेखर महोदय वा उक्तवान्, ते उक्तवन्तः स्युः यत् तत्र बृहद्धातुकुसुमाकरः इति एकं पुस्तकमस्ति।
अनेके कोशाः सन्ति। एकम् उदाहरणं पुरुष शब्द कुसुमाकरः इति। पुरुष तत्र सन्धिः अस्ति, तेन शब्द इति भवति। बृहत् शब्द कुसुमाकरः इति, बृहत् शब्द कुसुमाकरः इति भवति। अनन्तरं तथैव एतद् भवति, एतद् मुखपुटं तु गतं, तादृशमेव पुस्तकं, परन्तु बृहत् धातु कुसुमाकरः, बृहत् धातु कुसुमाकरः इति पुस्तकम् एतत्। सर्वे धातवः 10 गणाः, भू इति धातुः तथा आरभ्य चुर् गणः, चुरादिगणः, तथा तावत्पर्यन्तं सर्वेषां धातूनां 10 लकारेषु रूपाणि अत्र। अत्र शब्दकुसुमाकरे शब्दरूपाणि, रामः रामो रामाः तथा रूपाणि। तो एतत् पुस्तकद्वयं क्रीणन्तु, सम्यक् भवति। न आवश्यकं, परन्तु सत्यं वयं आन्लैन् माध्यमेन अपि रूपाणि प्राप्तुं शक्नुमः। परन्तु कदाचित् किं भवति, हस्ते पुस्तकं भवति चेत् वयं पठितुं शक्नुमः, अवगन्तुं शक्नुमः। न जानामि, भवन्तः प्रायः ऐफोन् अथवा अन्य स्मार्ट्फोन् सावी स्युः, तत्र भवन्तः पठितुम् इच्छन्ति, परन्तु मम तु एवं हार्ड् कापि एव आवश्यकं मम कृते। सो सुलभं भवति। अनन्तरं कदाचित् उदाहरणं किमपि क्रियापदं, तस्य धातुः क्रियापदं, उदाहरणं किमपि क्रियापदम् इति चिन्तयतु। उदाहरणं स्थापयति, तिष्ठति इति, ष्ठा इति, तत्र स्थापयति इति वयं पठामः, परन्तु ष्ठा इति तत्र क्रियापदं धातुः, परन्तु तद् न जानीमश्चेत् कष्टं भवति। तदर्थमेव हार्ड् कापी भवति चेत् सुलभं भवति तद् धातुः कः इत्यादिकम् अवगन्तुम्। अस्तु, अन्य कोऽपि प्रश्नः? महोदय, विधिलिङ्ग् लकारः भविष्यत्कालः दर्शयति? तत्र पुनः लकाराः, लकारः इत्युक्ते अवगच्छति किल, लकारः इत्युक्ते क्रियापदानां रूपाणि इति तत्र सामान्यतया। सो तत्र लकारः किमर्थं लकारः, तद् अनन्तरं पठामः। तत्र तन्निमित्तमपि किञ्चित् किं वदामः, एक्स्प्लेनेशन्, विवरणम् अस्ति तत्र। सो तत्र लकारेषु आहत्य 10 लकाराः, चक्रमहोदय पृष्टवान् आसीत्। सो 10 लकाराः सन्ति। आरम्भिक 10 लकारेषु एकः लकारः, लेट् इति लकारः अस्ति। तस्य लकारस्य रूपाणि केवलं वेदे एव भवन्ति। तदर्थमेव अहं कदाचित् जोक् रूपेण वदामि, लेट्, आङ्ग्लभाषया LATE, लेट्, आङ्ग्लपदं जानन्ति वा भवन्तः? कश्चित् जनः दिवङ्गतः भवति चेत् लेट् इति वदामः। सो तद् लेट् कथं तद् पूर्वं। सो तस्य लकारस्य रूपाणि लौकिकसंस्कृते न भवति, केवलं वेदे एव भवति। सो तेन किं जातं, 9 लकाराः अभवन्। परन्तु लिङ्ग् इति यः लकारः, तस्य विधा भवति, विधिलिङ्ग्, आशीर्लिङ्ग् इति रूपाणि भिन्नानि। सो तेन किं जातं, 10 एकं गतं 9, पुनः एकरीत्या विभजनम् अभवत्, तेन 10। सो 10 लकाराः इति वदामः। सो प्रति लकारं तत्र पुरुषत्रयं, यथा प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः, वचनत्रयं। सो 3 by 3 9 रूपाणि तत्र भवन्ति। सो 9 रूपाणि प्रति लकारं भवति। सो 10 लकाराः सन्ति। 10 लकारेषु 6 लकाराः कालसूचकाः, कालं सूचयन्ति। कालं नाम भूतकालः, वर्तमानकालः, भविष्यत्कालः। अनन्तरं 4 भावसूचकाः, कालं न सूचयन्ति, भावं सूचयन्ति। अस्तु वा? इदानीं प्रश्नः आगच्छति,
सत्यं देवशिष्यः पृष्टवान् गच्छतु तत्र कालः अस्ति वा इति। तस्मिन् विषये चिन्तयामः अनन्तरं तत्पूर्वं कालसूचकाः षड् इति उक्तवान्। वयं जानीमः कालः इत्युक्ते कालत्रयं भूतकालः वर्तमानकालः भविष्यत्कालः परन्तु कथं षड् लकाराः कालसूचकाः भवन्ति कालः तु त्रयमेव किमर्थं षड् लकाराः तन्निमित्तम् इति किमर्थमित्युक्ते पश्यन्तु तत्र मीन् संस्कृतं नाम एकरीत्या मीन् मम अभिप्रायः यथा अन्येपि वदन्ति यथा अन्यभाषाः सन्ति तथा नास्ति संस्कृतं किञ्चन वैशिष्ट्यम् अस्ति वयं सामान्यतया किं कुर्मः तत्र वयं साम्प्रतं यदस्ति वर्तमानं तस्मिन् विषये न चिन्तयामः बहुधा वयं ओ एवम् अभवत् एवं न करणीयमासीत् ओ मम एतद् अभवत् केवलं यत् गतं तस्मिन् विषये बहु चिन्तनं कुर्मः अथवा अग्रे यद् भवति तस्मिन् विषये ओह तद् भविष्यति तद् भविष्यति चेत् सम्यक् एवं करिष्यामि चेत् तद् सम्यक् एवं भविष्यत्कालविषये चिन्तयामः वर्तमानकाले न चिन्तयामः तदनुगुणमेव तत्र किम् अस्ति भूतकालस्य तत्र निमित्तमेव कालत्रयं लकारत्रयम् अस्ति भूतविषये भूतकालविषये वक्तुं काल लकारत्रयं भविष्यत्कालविषये वक्तुं लकारद्वयं सो 3+2 तत्रैव भवति इत्युक्ते अस्माकं मानवानां चिन्तनं तत्रैव भूते अथवा भविष्यति एव भवति वर्तमानकालस्य एकमेव लट् लकारः पश्यन्तु व्याकरण लकारान् एव पठामः तेन अवगच्छामः भूतमपि मास्तु मीन् भूतं नाम भूतकालस्य विषये आम् यदि किमपि कृतम् अनुभवः भवतु भविष्यति अस्तु एतत् करणीयं मया परन्तु तन्निमित्तम् इदानीं चिन्तनीयम् इदानीं किं करोमि इति साम्प्रतं वर्तमानः सो तथा अवगतं सो कालसूचकाः षड् तेषु त्रयः भूतकालं सूचयन्ति द्वयं भविष्यत्कालं सूचयन्ति एकः कालः वर्तमानकालः लट्लकारः अस्तु वा तथैव चत्वारः भावसूचकाः सन्ति भावसूचकः इत्युक्ते कालं न दर्शयन्ति परन्तु भावं सूचयन्ति भावं नाम उदाहरणं गच्छतु इति क्रियापदं गच्छतु अथवा गच्छतु आज्ञा अथवा प्रार्थना तत्र भवति तत्र तु कालः नास्ति एकरीत्या मम अहं भवन्तं पृच्छामि भवान् गच्छतु इति अथवा आगच्छतु इति अथवा खादतु इति तत्र सो भावः अस्ति तत्र कालः नास्ति परन्तु एकरीत्या कालः अपि तत्र अस्ति इत्युक्ते अहं वदामि ए देवशिष्य भवान् पठतु सो तत्र पठनक्रिया अस्ति किल तद् अभवत् वा न अभवत् इदानीं भवति वा अग्रे भवति इदानीं न भवति सो एकरीत्या भूतकालः नास्ति वर्तमानकालः नास्ति एकरीत्या तद् भविष्यत्कालं सूचयति इत्युक्ते सा क्रिया न अभवत् किल तदर्थमेव सो तत्र परन्तु कालसूचकः इति न वदामः अवगच्छति वा देवशिष्यः सो तथैव गच्छेत् उदाहरणं संभावनार्थे विध्यर्थे अपि तत्रापि तद् सा एव स्थितिः सा क्रिया न अभवत् सा क्रिया अधुना न प्रवर्तते सा क्रिया अग्रे भवेत् प्रायः तदर्थे भविष्यत्कालः इति चिन्तयितुं शक्नुमः मीन् यदि तत्र ते वदन्ति किल वी हैव टू गिव सम टैग टू दैट तर्हि भविष्यत्कालस्य टैग दातुं शक्नुमः परन्तु तत्र वदामश्चेत् तथा न भवति तथा न वक्तुं न शक्नुमः अस्तु वा तथैव तत्र गच्छेत् इति तत्र विधिलिङ्ग्
गम्यात् इति तत्र आशीर्लिङ्ग् भवति तत्र आशीः तत्रापि तदेव भवान् 100 वर्षाणि जीवेत् यः आशीर्वादं ददाति अथवा आशीर्वादं प्राप्नोति जनद्वयमपि न जानाति 100 वर्षाणि सः जनः जीवति वा न वा इति जीवेत् इति भविष्यत्काले तत् सो तथैव अपर एकः कालः क्षम्यतां लकारः लृङ् लकारः तद्विषये वयम् अनन्तरं पठामः अवगतं 4 भावसूचकाः सो भवद्भिः किं आम् न महोदय सम्यक् अद्य सम्यक् इदानीं श्रूयते वा आं श्रूयते अस्तु सो 10 लकाराः सन्ति एतेषु 10 लकारेषु धातूनां रूपाणि भवन्ति तत्र 10 लकारेषु 6 लकाराः कालसूचकाः 4 भावसूचकाः उदाहरणं लट् लकारः वर्तमानकाले गच्छतु इति लकारः आज्ञाप्रार्थनादिषु अवगतम् मीन् यथा नीरज महोदयः उक्तवान् किल सूक्ष्मपरिचयः सूक्ष्मपरिचयार्थम् एतत् पुस्तकं क्रीणातु पठतु इतः परं पूर्वमपि उक्तवान् पुनः वदामि तत्र चमसपोषणम् इति अस्ति किल जानन्ति वा स्पून् फीडिङ्ग् न भवति भवद्भिः अपि तत्र अभ्यासः करणीयः पठनीयम् इत्यादिकम् अस्तु अन्य प्रश्नः सो तर्हि दिनद्वयस्य अपि भवन्तः जानन्ति अस्तु अग्रे सरामः तर्हि अत्र अद्य किं पठनीयं किञ्चित् अहमपि तत्र अन्तिमक्षणे अहं सूचितः अस्तु अत्र एतत् स्वीकुर्मः शेर् करोमि तेन भवन्तः जानन्ति किं पठामः इति द्रष्टुं शक्नुवन्ति आं महोदय सो तर्हि तृतीय दिनस्य अत्र अस्ति किञ्चित् एतत् कुर्मः तो यावशक्य तावत् अद्य प्रयोगविषये सामान्यतया तत्र पवन महोदय किं 9 to 10:30 करोति अथवा 9 to 11 करोति 9 to 10:30 9 to 10 9 to 10 एव वा 9 to 10:30 10:30 अस्तु अस्तु सो प्रयोगः इति प्रायः अत्र तु प्रयोगः इति अस्ति कर्तरि कर्मणि भावे प्रयोगाणां परिचयः पुनस्मारणम् अभ्यासः करपत्रे अस्ति तद् वयं पठामः अनन्तरं कर्तरि कर्मणि भावे प्रयोगः इति प्रयोगत्रयं तत्र क्रियापदानां रूपाणि कथं भवन्ति भिन्नेषु लकारेषु इति लटि लट् सो किमर्थमत्र लटि लुटि लोटि लङ्गि विधिलिङ्गि इति अस्ति तत्र का विभक्तिः सप्तमी विभक्ति किं वचनम् एकवचनं टकारः टकारान्तः पुल्लिङ्ग वा नपुंसकलिङ्गः किमपि भवतु टकारान्तः लट् शब्दः लट् लट् लटौ लटः इति भवति सप्तमी एकवचने लटि लटोः लटा लट्सु इति भवति सो इदानीं यत् एग्जाम्पल् दत्तवान् अहं तु न जानामि कदापि अहं लट् लकारस्य रूपाणि लट् इति शब्दः तस्य रूपाणि कदापि अहं न पठितवान् परन्तु अहं जानामि
हलन्तशब्दानाम् एवं भवति इति। सो तदर्थमेव भवन्तः अपि किं कुर्वन्तु, भवन्तः तु अत्र अनेके IT क्षेत्रे कार्यं कुर्वन्ति। सो पैटर्न रिकग्निशन भवन्तः जानन्ति किल, सो तद् भवन्तः अवगच्छन्तु। कथम् एतद् भवति, किञ्चित् पैटर्न कथं, तदनुगुणं यदा कदापि किमपि भवतु भवन्तः वक्तुं शक्नुवन्ति। उदाहरणं तकारान्त पुल्लिङ्ग भवत् शब्दः वयं जानीमः, भवति, भवतोः, भवत्सु इति भवति इति। अप्राक्सिमेट्लि लटि, लटोः, लट्सु इति भवति, तावदेव। अवगतं? फैण्ड् एण्ड् रीप्लेस् तत्र तादृशं तत्र अवगच्छन्ति वा? यत् वदामि तथा पठनीयं, तेन सुलभं भवति। अस्तु, पुनः गच्छामः तत्र। सो तर्हि प्रयोगविषये तद्भवति। अनन्तरं तत्र क्रियापदानां रूपाणि भिन्नेषु प्रयोगेषु कथं भवन्ति इति। अनन्तरं तत्र तव्यत् अनीयर् इति प्रत्ययद्वयं भवति। पुनः एतद्वयमपि कृदन्त प्रत्ययौ, कृत् प्रत्ययौ। कृदन्त इति रूपं भवति, परन्तु तव्यत् अनीयर् इति। वयं तु पूर्वं प्राथमिकस्तरे तवतु, गतवान्, गतवती, गतवत् पठितवन्तः, अथवा त्वा इति गत्वा तथा पठितवन्तः, अथवा तुमुन् गन्तुम् इति पठितवन्तः। तथैव अत्र तव्यत् अनीयर् इति प्रत्ययद्वयं, तयोः रूपाणि यदा तौ प्रत्ययो भवतः तदा कर्मणि प्रयोगे वाक्यानि कथं तद् किञ्चित् पठामः। तथैव भावे प्रयोगे अपि पठामः। एतत् सर्वम् अत्र अस्ति। सो विशेषतया प्रयोगविषये अनन्तरं प्रयोगेषु क्रियापदानां रूपाणि कथं भवन्ति। अवगतवन्तः? इत्युक्ते अंशः कः इति। अस्तु, तर्हि प्रयोगः इत्युक्ते किं पठामः। वयं तु जानीमः। इदानीम् एकैकं वाक्यं वदतु, अस्तु वा? सरलं वाक्यं, क्रियापदं भिन्नं क्रियापदं भवतु, वाक्यमपि भिन्नं भवतु। उदाहरणं कोऽपि वदति रामः, अपरः वदतु रामाय, अपरः वदतु गुरुः इति, किमपि तथा, अस्तु वा? तेन वयं भिन्नानि वाक्यानि वदामः, भिन्नानि पदानि शृणुमः अपि, अस्तु वा? हा, तर्हि शैलश्री भगिनी एकं वाक्यं वदतु। यत् कर्तरिप्रयोगे इत्युक्ते यथा बालकः किमपि करोति, उदाहरणं तद् सो पदत्रयं भवतु, पर्याप्तम्। अथवा एवं कुर्मः, प्रथमं क्रियापदं वदामः, अनन्तरम् एकं वाक्यं वदामः। प्रथमं क्रियापदम्, अनन्तरं वाक्यं। यावश्यके तावत् परस्मैपदी क्रियापदानि एव स्वीकृत्य वदन्तु, आत्मनेपदी इदानीं मास्तु। शैलश्री भगिनी। पिबति, बालकः जलं पिबति। लिखतु भवती अपि। हाँ, विद्या भगिनी। बालकः कन्दुकेन क्रीडति। कन्दुकं। हाँ, तत्र मास्तु। तो तर्हि तत्र भवती अनचार्टेड टेरिटरी गतवती अस्ति इदानीं। सो तर्हि बालकः क्रीडति। अस्तु, बालकः क्रीडति। शिवमहोदय, क्रियापदं प्रथमं। सो तदेव अहं वदामि, प्रथमं क्रियापदं वदन्तु। अहं वदामि, विद्या भगिनी तत् रुब्रिक् फालो न कृतवती, एवमेव वाक्यम् उक्तवती। सो प्रथमं क्रियापदं वदतु, तदा अहं वदामि अग्रे वाक्यं भवान् अथवा भवती वदतु वा न वदतु वा इति, अथवा भिन्नं क्रियापदं भवतु वा इति। प्रथमं क्रियापदं वदतु। खादति। खादति, वाक्यं वदतु। बालकः अन्नं खादति। बालकः मास्तु, अहं किम् उक्तवान्? रामः, रमा, गुरुः, हरिः इत्युक्ते बालकः अपि सम्यक् एव। तत्र शिक्षकः, शिक्षिका, चालकः, सचिवः, अथवा अन्यत् किमपि, सुहृत्,
तादृशं भवन्तः पठितवन्तः किल इदानीं तत्र किं हलन्तशब्दानां रूपाणि किञ्चित् पठितवन्तः सन्ति। शिवमहोदय खादति क्रियापदं वाक्यं शिशुः दुग्धं पिबति। शिशुः अस्तु पिबति इति क्रियापदम् अस्तु लिखतु शिशुः दुग्धं पिबति लिखतु। चन्दा भगिनी क्रियापदं गायति गायति वाक्यं सा गीतं गायति सा गीतं गायति सम्यक्। कुन्वर् महोदय क्रियापदं गच्छति गच्छति वाक्यं रामः वनं गच्छति। सम्यक् लिखतु। नीरज महोदय क्रियापदं नयति हाँ नयति नयति वाक्यं अश्वः भारं नयति अश्वः भारं नयति। अस्तु दीप्ति भगिनी अस्ति वा तत्र? अस्ति। क्रियापदं भगिनी धावति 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 मास्तु। सो तदेव विद्या भगिनी अवगतवती किल? धावति मास्तु अन्यत् किमपि क्रियापदं भिन्नं क्रियापदम् इच्छति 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 वाक्यं सीताफलम् इच्छति सीताफलम् इच्छति। कृष्ण महोदय नयति महोदय नयति अभवत् भिन्नं क्रियापदं क्रीणाति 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 सम्यक् उत्तमं क्रीणाति वाक्यम् अहं पुस्तकं क्रीणामि। अस्तु अहं पुस्तकं क्रीणामि। अस्तु उत्तमं। सबिहा भगिनी क्रियापदं हसति हसति मास्तु भवती हसतु वयं सर्वे हसामः सम्यक् एव परन्तु इदानीं हसति इति क्रियापदं मास्तु। प्रक्षालयति प्रक्षालयति उत्तमं वाक्यं गृहिणी पात्रं प्रक्षालयति गृहिणी पात्रं प्रक्षालयति तद् पोलिटिकली करेक्ट् नास्ति भगिनी। पतिः पात्रं प्रक्षालयति no politically correct न realistically correct नास्ति इति वास्तविकं नास्ति। अस्तु देवशिष महोदय क्रियापदं पृच्छति पृच्छति वाक्यं छात्रः प्रश्नं पृच्छति छात्रः प्रश्नं पृच्छति। तत्र भवन्तः इदानीमपि तत्र किं वदामः कम्फर्ट् जोन् मध्ये एव सन्ति ततः बहिरागच्छन्तु। अकारान्त पुल्लिङ्गशब्दः एव बालकः छात्रः इत्यादिकं यथा शिवमहोदय उक्तवान् किल शिशुः उकारान्तः तथा चिन्तयन्तु। माया भगिनी क्रियापदं पचति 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 मास्तु किमर्थमिति अनन्तरं वदामि। लिखति लिखति वाक्यं विभा कथां लिखति विभा कथां लिखति। चक्रमहोदय नमन्ति एकवचने नमति नमति। अस्तु वाक्यं भक्तः देवं नमति। अस्तु दिनेश महोदय क्रियापदं प्रेषयति प्रेषयति वाक्यं गुरुपत्रं प्रेषयति गुरुः पत्रं प्रेषयति। इदानीं वयं तु चतुर्थस्तरे स्मः तत्र यदा एवं वाक्यानि वदामः तत्र विसर्गः इत्यादिकं सत्यं सन्धिः इत्यादिकमपि भवति परन्तु तद् अनन्तरं पठामः। अधुना तु गुरुः किमर्थमित्युक्ते तद् आवश्यकमस्ति प्रयोगविषये पठितुम् अग्रे तदर्थमेव गुरुः पत्रं प्रेषयति।
ज्योति भगिनी वदति वाक्यं माता पुत्रं वदति सरणीकर महोदय क्रियापदं क्रीडति क्रीडति मास्तु वदति is over. पृच्छति पृच्छति अभवत् परन्तु पृच्छति। चिन्ता नास्ति पृच्छति वदतु चिन्ता नास्ति वाक्यं वदतु गुरुः प्रश्नं पृच्छति गुरुः प्रश्नं पृच्छति अस्तु महोदय भवतः नाम कथं तस्य उच्चारणं करणीयं सरणीकर असारणीकर किम् उक्तवयं सारणी सा अथवा स ह्रस्व अथवा दीर्घ नो सा सारणीकर दीर्घ सारणीकर सारणीकर अस्तु हितेश महोदय हरति हरति हरिः पापं हरति हरिः पापं हरति अस्तु सो इदानीं वयम् एतत् उक्तवन्तः एतत् सर्वं कर्तरी प्रयोगः इति अस्ति तत्र कर्तरी प्रयोगः इत्युक्ते क्रियापदमस्ति उदाहरणं शरशी भगिनी भवत्याः क्रियापदं किम् पिबति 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 भवत्याः वाक्यं किम् आसीत् बालकः जलं पिबति तदेव वाक्यम् आसीत् वा भवत्याः अस्तु बालकः जलं पिबति इति अस्ति सो तत्र पिबति इति भवति क्रियापदं कः पिबति बालकः बालकः पिबति सो कः पिबति बालकः पिबति सो काचित् क्रिया अस्ति तां क्रियां कः करोति बालकः करोति इति अस्ति सो तत्र करोति इति किं वचनं शरशी भगिनी एकवचनम् बालकः इति किं वचनं एकवचनं करोति इति कः पुरुषः भवती जानाति किल पुरुषः इति क्रियापदविषये प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः प्रथमपुरुषः बालकः इति कः पुरुषः प्रथमपुरुषः अस्तु वा सो तत्र किं भवति क्रियापदं कर्तृपदं भवति सो तत्र क्रियापदम् अस्ति कर्तृपदं नाम यः क्रियां करोति सः कर्ता भवति कर्तृपदमिति वदामः यत् पदं तत् कर्तारं सूचयति कर्ता ऋकारान्तः पुल्लिङ्गः कर्तृशब्दः कर्ता कर्तारौ कर्तारः कर्तारं कर्तारौ कर्तृ दीर्घः ऋकारः आगच्छति कर्तारं यत् पदं कर्तारं सूचयति तत् पदं भवति कर्तृपदम् अस्तु वा सो अत्र तु बालकः इति कर्तृपदं सो तत्र किं भवति सः बालकः तां क्रियां इत्युक्ते पिबति इति तत्र पानक्रियां सः करोति बालकः पिबति बालकः किं पिबति बालकः जलं पिबति तत्र कर्मपदमपि भवति तत्र सो वाक्यमस्ति वाक्यपदत्रयम् अस्मिन् वाक्ये पदत्रयमस्ति पिबति बालकः अनन्तरं जलम् इति अस्ति पिबति कः पिबति बालकः पिबति बालकः किं पिबति बालकः जलं पिबति अत्र वयं किं वदामः पिबति इति क्रियापदम् बालकः इति कर्तृपदं नाम सः एव
कर्ता इत्युक्ते सः तां क्रियां करोति इति। अनन्तरं यत् तत्र स पिबति किल, किमपि पिबति किल सः, तदेव कर्म, कर्मपदमिति वदामः। बालकः जलं पिबति, कर्तृपदं, कर्मपदं, क्रियापदं। बालकः जलं पिबति। अवगच्छन्ति? आं महोदय। आं महोदय। आं महोदय। अस्तु। अत्र इतोपि तत्र पूर्वम् अहम् एकवारम् उक्तवान् आसम्, संस्कृतव्याकरणे यथा अन्यभाषासु अपि भवति, अत्रापि वाक्यानि भवन्ति। वाक्येषु क्रियापदमेव अतिमुख्यं भवति। अहं कदाचित् उक्तवान् आसं प्रायः यत् वाक्यपदानि भवन्ति, वाक्यं पदानां वनम् इति चिन्तयामः, वनम् अरण्यम् इति चिन्तयामः। वने सिंहः एव राजा भवति किल, तथा वाक्यमिति पदवने क्रियापदमेव राजा भवति, इत्युक्ते मुख्यम् इति अर्थः तत्र। अस्तु वा? क्रियापदमेव मुख्यं भवति। तद् क्रियापदम् अस्ति किल, तेन क्रियापदेन सह अन्येषां पदानां सम्बन्धः भवति। सम्बन्धः उदाहरणं बालकः इति अस्ति, बालकः अनन्तरं पिबति, कश्चित् सम्बन्धः वर्तते। अनन्तरं पिबति, किं पिबति? जलं पिबति, जलम् इति पदं, पिबति इति पदं, तयोः सम्बन्धः वर्तते। सो एवं प्रतिपदं भवतु, तत् तेन पदेन सह क्रियापदे तस्य पदस्य कश्चित् सम्बन्धः क्रियापदेन सह भवति, तदर्थमेव क्रियापदं मुख्यं भवति। सः सम्बन्धः अस्ति किल, सः सम्बन्धः एव संस्कृतव्याकरणे वयं वदामः कारकम् इति। तद् वयम् अनन्तरं पठामः, इदानीं न पठामः, प्रायः अग्रिमस्तरे पठामः। कारकम् इति तत्र वदामः। कारकम् इत्युक्ते वाक्यं, वाक्ये क्रियापदं, क्रियापदेन सह अन्येषां पदानां सम्बन्धः भवति, सः सम्बन्धः एव कारकम् इति उच्यते। अनन्तरं कारकं प्रथमं भवति, इत्युक्ते पदानां किं कारकम् इति वयं वदामः, तदनुगुणम् अनन्तरं विभक्तिं योजयामः। तद् वैशिष्ट्यं केवलं संस्कृतभाषायाम् अस्ति, अन्यासु भाषासु नास्ति। तदर्थमेव तत्र रामः, उदाहरणं शरशिभगिन्याः वाक्यमिदस्ति, बालकः जलं पिबति, बालकः पिबति जलं, पिबति बालकः जलं, बालकः किमपि भवन्तः कुर्वन्तु, परमिनेशन् काम्बिनेशन्, सो तद् अर्थः तदेव भवति, बालकः जलं पिबति इत्येव अर्थः भवति। अन्यासु भाषासु तथा न भवति, तत्र उल्टा पल्टा भवति चेत् उल्टा पल्टा एव अर्थः भवति। अत्र तु समानः एव अर्थः। किमर्थम् इत्युक्ते कारकम् इति वैशिष्ट्यम् अस्ति अत्र। अनन्तरमेव विभक्तिः अत्र योजना भवति। अस्तु वा? अन्यासु भाषासु विभक्ति व्यवस्था वर्तते, परन्तु कारकमिति व्यवस्था नास्ति तत्र। प्रादेशिकभाषासु प्रायः स्यात्, मराठी, कन्नड, तेलुगु इत्यादिषु भाषासु स्यात्, परन्तु यथा संस्कृते अस्ति तथा न स्यात् तत्र। अस्तु, अग्रे सरामः। बालकः जलं पिबति, कर्तृपदं, कर्मपदं, क्रियापदम्। इदानीम् अस्मिन् वाक्ये क्रियापदम् अस्ति। क्रियापदं किं? पिबति इति क्रियापदं। तत्र किं वचनं? एकवचनं। कः पुरुषः? प्रथमपुरुषः। क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च। लिखितवन्तः वा? आम्, प्रथमं लक्षणं किमस्ति कर्तरिप्रयोगस्य?
क्रियापदं कर्तृपदस्य कर्तृपदम् अनुसरति पुरुषे वचने च। इत्युक्ते प्रथमपुरुषः भवति चेत् प्रथमपुरुषे एव क्रियापदमपि भवति। कर्तृपदम् एकवचने अस्ति चेत् एतदपि एकवचने भवति। उदाहरणं बालकः नास्ति, बालकाः इति तत्र बहुवचनं भवति। तत्र किं भवति शैलश्री भगिनी? पिबन्ति। पुनः वदतु वाक्यं। बालकाः जलं पिबन्ति। हाँ, सो इदानीं किं जातं? बालकः इति एकवचने, पिबति इति एकवचने, बालकाः इति बहुवचने, पिबन्ति इति अभवत्। इदानीं शैलश्री भगिनी भवती वदतु, तत्र बालकः नास्ति, भवान् इति अस्ति इति चिन्तयामः। भवान् मास्तु, क्षम्यताम्, अहम् इति चिन्तयामः। वाक्यं किम्? अहं जलं पिबामि इति अस्ति। बहुवचने? वयं जलं पिबामः। अत्र किं जातं? पिबामः इति क्रियापदं कर्तृपदम् अनुसरति। कुत्र? पुरुषे वचने च। सो तत्र वयम् इति उत्तमपुरुषे अस्ति, तदर्थमेव पिबामः इति उत्तमपुरुषे रूपम्। वयम् इति बहुवचने अस्ति, तदर्थमेव पिबामः इति बहुवचने। इत्युक्ते कर्तरिप्रयोगे क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च। अवगच्छन्ति वा सर्वे? आं महोदय। सर्वे अत्र सन्ति किल? यत् वदामि अवगच्छन्ति। सो प्रथमं लक्षणं। द्वितीयं लक्षणं लिखन्तु। इदानीं शैलश्री भगिनी भवती वदतु, भवत्याः वाक्यं किम्? बालकः जलं पिबति। पिबति। बालकः जलं पिबति इति अस्ति। सो बालकः इति का विभक्तिः? प्रथमा विभक्तिः। हाँ, प्रथमा विभक्तिः। एकवचन। न एकवचनं। विभक्ति अहं किं प्रथमा का विभक्ति इति पृष्टवान्। का विभक्तिः? प्रथमा विभक्तिः। प्रथमा विभक्तिः। वचनस्य अभवत् पूर्वमेव, तत्र पुरुषे वचने च अभवत् किल, तदभवत्। इदानीं तु विभक्तिः एव। प्रथमा विभक्तौ अस्ति। द्वितीयं लक्षणं कर्तरिप्रयोगस्य। कर्तृपदं प्रथमा विभक्तौ भवति, अथवा कर्तृपदस्य रूपं प्रथमा विभक्ति रूपम्। कर्तृपदं प्रथमा विभक्तौ पुनरा का विभक्तिः? विभक्तौ। सप्तमी। वचनम्? एकवचनं। लिंगं? स्त्रीलिंगं। स्त्रीलिंगं। विभक्तिः। तानि सर्वाणि स्त्रीलिंगपदानि। इत्युक्ते विभक्तिः, भक्तिः, प्रगतिः, गतिः, दृष्टिः, श्रुतिः, स्मृतिः, एतत् सर्वं, बुद्धिः, सर्वं तत्र कृदन्तरूपाणि तत्रापि, परन्तु स्त्रीलिङ्गे एव भवति। अस्तु। पुनः बालकः जलं पिबति। बालकः इति तत्र प्रथमाविभक्तौ भवति। सो कर्तरिप्रयोगे द्वितीयं लक्षणं भवति कर्तृपदं द्वितीया विभक्तौ क्षम्यतां प्रथमा विभक्तौ भवति। अस्तु वा? शैलश्री भगिनी पुनः वाक्यं वदतु भवत्याः। बालकः जलं पिबति। बालकः जलं पिबति। सो इदानीम् अवशिष्टं किमस्ति? कर्मपदं। कर्मपदं किमस्ति? जलं। का विभक्तिः? द्वितीया विभक्ति। कर्तरिप्रयोगे कर्मपदं द्वितीया विभक्तौ भवति। अस्तु वा? सो त्रीणि लक्षणानि कानि कर्तरिप्रयोगस्य? कर्तरिप्रयोगे यद् वाक्यं भवति तस्य वाक्यस्य लक्षणानि कानि? प्रथमं लक्षणं किम्? कर्तृपदम् अनुसरति पुरुषे वचने च। क्रियापदम् अनुसरति। क्रियापदं कर्मपदं कर्तृपदम् अनुसरति। कर्तृपदं तद् इम्पार्टेण्ट्। क्रियापदं
कर्तृपदम् कर्मपदम् अनुसरति अनुसरति पुरुषे वचने च वचने च अथवा क्रियापदं पुरुषे वचने च कर्मपदम् अनुसरति इति अपि अनुसरति। लेखितुं शक्नुमः। हितेश द्वितीयं लक्षणं किम्? कर्तृपदं प्रथमा विभक्तौ भवति। उत्तमं। ज्योति भगिनी तृतीयं लक्षणं किम्? कर्तरिप्रयोगे कर्मपदं द्वितीयविभक्तौ भवति। अवगतम्। अत्र कस्यापि प्रश्नः अस्ति वा? नास्ति। सो उदाहरणं तत्र उदाहरणरूपेण वयं किम् उक्तवन्तः? शरशी भगिनी भवती पुनः भवत्याः वाक्यं परन्तु बहुवचने वदतु। बालकाः जलं पिबन्ति। सो तत्र केवलं वचनपरिवर्तनं कृतवती, केवलं कर्मपद क्षम्यतां कर्तृपदस्य क्रियापदस्य च कर्मपदस्य परिवर्तनं न आवश्यकं। तत्र जलानि इति न आवश्यकम्, अस्तु वा? सो केवलं तत् पर्याप्तम्, अस्तु वा? सो तर्हि तत्र वचनपरिवर्तनं नाम कर्तृपदस्य क्रियापदस्य एव, कर्मपदस्य न आवश्यकम्, अस्तु वा? एतद् कर्तरिप्रयोगः। इदानीं यत् वाक्यं वयं लिखितवन्तः तदेव वाक्यं स्वीकुर्मः, परन्तु वयं कर्मणि प्रयोगे परिवर्तनं कृत्वा वदामः। समयः नास्ति, 4 निमिषाः एव सन्ति, तदर्थमेव 4 निमिषाः एव सन्ति, शीघ्रं वदामः, अस्तु वा? शरशी भगिनी कर्मणि प्रयोगे वाक्यं वदतु। जानन्ति चेत् वदन्तु, न जानन्ति न जानामि इति वदन्तु, चिन्ता नास्ति, सङ्कोचः मास्तु। शीघ्रं आम् अथवा न। आम् वदतु, न महोदय। अस्तु विद्या भगिनी, समयः नास्ति, तदर्थमेव। विद्या भगिनी भवत्याः वाक्यं। कर्मणि प्रयोगः। प्रथमं तु भवत्याः वाक्यं वदतु, कर्तरिप्रयोगे, अनन्तरं कर्मणि प्रयोगे वदतु। बालकः फलं खादति। आम् अथवा न जानाति वदतु। विस्मरति। अस्तु शिवमहोदय। बालकः बालकेन। महोदय प्रथमं तु कर्तरिप्रयोगस्य वाक्यम्, अनन्तरं कर्मणि प्रयोगस्य वाक्यम्। शिशुः दुग्धं पिबति। जानाति न जानाति? शिशुना दुग्धं पिबति। पीयते। पीयते। अस्तु चन्दा भगिनी। सा गीतं गायति। तया गीतं तया I don't know how to do gayanti. गीयति। तया गीतं गीयते। कुन्वर्। रामः वनं गच्छति, रामेण वनं गम्यते। अस्तु नीरज महोदय। अश्वः भारं नयति। भारः अश्वेन नीयते। दीप्ति भगिनी। सीता फलम् इच्छति, सीतया फलम् इच्छते। इच्छते न, तत्र ईष्यते इति भवति। ईष्यते। अस्तु माया भगिनी। विभया कथां प्रथमं तु कर्तरिप्रयोगे वाक्यं। विभा कथां लिखति, विभया कथा न जानामि। लिख्यते। देवशीष। छात्रः प्रश्नं पृच्छति, छात्रेण प्रश्नः
पृच्छेत् न पृच्छ्यते पृच्छते पृच्छ्यते पृच्छ्यते पृच्छते सबिहा भगिनी गृहिणी पात्रं प्रक्षालयति गृहिण्या पात्रं प्रक्षाल्यते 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 कृष्ण महोदय बालकः लड्डुकं खादति बालकेन लड्डुकं खाद्यते चक्र महोदय भक्तः देवं नमति भक्तेन देवः नम्यते दिनेश महोदय गुरुः पत्रं प्रेषयति गुरुणा पत्रं प्रेषयते प्रेष्यते प्रेष्यते ज्योति भगिनी माता पुत्रं वदति मात्रा पुत्रः उच्यते सारणिकर महोदय गुरुः प्रश्नं पृच्छति गुरुणा प्रश्नः उच्यते पृच्छ्यते हितेश हरिः पापं हरति हरिणा पापं हर्यते प्रायः ह्रियते ह्रियते इति भवति प्रायः शैलश्री भगिनी बालकेन जलं पास्यति पीयते पीयते पिबति पीयते सो इदानीं भवन्तः विद्या भगिनी भवती अपि भवती समापितवती वा अथवा उक्तवती वा भवती पूर्वं न उक्तवती न वदतु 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 वाक्यं किं कर्तरिप्रयोगे वाक्यं बालकः फलं खादति बालकेन केन फलं खाद्यते खाद्यते बालकेन ओके बालकेन फलं खाद्यते खाद्यते इदानीम् एतस्य रेकार्डिङ्ग् अहं प्रेषयामि भवतां कृते भवन्तः किं कुर्वन्तु अन्तिमक्षणे इत्युक्ते इदानीं प्रायः 7:28 to 7:32 चत्वारः निमेषाः अभवन् इदानीम् एतस्मिन् समये वयम् अत्र प्रयोगपरिवर्तनं कृतवन्तः अस्माकं स्वस्ववाक्यस्य भवन्तः सर्वं अन्ये किं वक्तवन्तः शृण्वन्तु तत्र किञ्चित् पैटर्न् अस्ति तद् पैटर्न् किम् इति अग्रिमसप्ताहे भवन्तः मां वदन्तु अस्तु वा तद् अनन्तरं कुर्मः एतद् भवन्तः पैटर्न् कुर्वन्तु इत्येव तन्निमित्तमेव अहं यद्यपि जानामि भवन्तः सर्वे न जानीयुः इति रूपाणि तथापि एकवारं भवन्तः एतद् एवं भवति इति अवगच्छन्ति अन्यत् सर्वं सुलभं भवति अस्तु वा राकेट् सैन्स् नास्ति अस्तु अग्रे इदानीं तत्र मङ्गलश्लोकम् उक्त्वा समापयामः हितेश महोदय सर्वे भवन्तु सुखिनः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 सम्यक् इदानीं भवन्तः जानन्ति अमेरिकादेशे केनडादेशे अन्यत्र प्रायः अक्टोबर् मासः हिन्दू परम्परा मासः इति आचर्यते तत्र हिन्दू हेरिटेज् मन्त् इति अक्टोबर् इस् हिन्दू हेरिटेज् मन्त् इति वयं यत्र स्मः उदाहरणं किमपि नगरं भवतु तत्र सिटी कौन्सिल् इति भवति अथवा टौन् किमपि अड्मिनिस्ट्रेशन् इति भवति किल ततः वयं तान् सम्प्रार्थ्य एतद् प्राप्तुं शक्नुमः तेषां तत्र प्रोक्लमेशन् किमपि भवति किल ते कुर्वन्ति इफ् यु गो अण्ड् अप्रोच् देम् किञ्चन प्रासेस् भवति सो तत् कर्तुं शक्नुमः अक्टोबर् इस् हिन्दू हेरिटेज् मन्त् इति अनेके कुर्वन्तः सन्ति सो भवन्तः अपि कुर्वन्तु
तथैव अस्मिन् मासे भिन्नाः संस्थाः संस्कृतभारती अपि भिन्नान् कार्यक्रमान् आयोजयन्ति हिन्दूपरम्पराविषये इत्यादिकं। अस्माकमपि प्रायः भवेत् आन्लैन् माध्यमेन कदाचित् भवति अथवा स्थानीयस्तरे भवेत्। सो भवन्तः भागं वहन्तु, अस्तु वा? तर्हि पुनः मिलामः। शुभरात्रिः। महोदय शुभरात्रिः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। शुभरात्रि।